कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। तद्वदतु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। इदानीं विष्णु सहस्रनाम स्तोत्रे किं तत् पदं पद्मावती जानाति वा? विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च परमात्मा अभूत् किल अभूत् अनन्तरं मुक्तानां परमागतिः तद्वक्तव्यं वा? अभूत् अभूत्। इदानीम् अन्यः शब्दः कः ट्रान्स्लेट् करोति भवती? प्रयत्नं करोमि। नैव संस्कृतं ज्ञातव्यं किल अतः इदानीं मुक्तानां परमागतिः इति वर्तते शब्दः। ये मुक्ताः जनाः वर्तन्ते तेषामपि अयं भगवान् श्रीकृष्णः एव परमागतिः इति अत्र उच्यते। मुक्तानां परमागतिः तदेव भागवतेपि तदेव उक्तम् इति। भागवते प्रह्लादः किम् उक्तवान्? प्रह्लादः भागवते प्रह्लादः यदा हिरण्यकशिपुः आगतः प्रह्लादं स्वीकृत्य यद्यत् भवता अधीतं वर्तते तत्र किञ्चिदुच्यताम् इति हिरण्यकशिपुः उक्तवान्। तदानीं प्रह्लादः किम् अकरोत्? श्रवणं कीर्तनं विष्णोः मननं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् इति उक्तवान्। तदेव मया अधीतम् इति। तदा हिरण्यकशिपुः क्रुद्धः सञ्जातः। परन्तु तत्र श्रवणं कीर्तनं विष्णोः मननं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् इति वर्तते। आत्मनिवेदनम् इत्यस्य अर्थः अयमेव। मुक्तस्यापि ममान्तस्थः नियन्तैव हरिः सदा इति ज्ञानं समुद्दिष्टं सम्यक् आत्मनिवेदनम् इति मध्वाचार्यैः भागवत तात्पर्ये उक्तम्। एवञ्च तस्य आत्मनिवेदनम् इत्यस्य अर्थः कः? मुक्तानां परमागतिः। नतालिया, you got it? Not everything. Not everything. इदानीं सा किं वदति पद्मावती? Я не успела саму шлоку услышать, которую Мадвачарья дает в комментарии к этому стиху, но, в общем, суть была такая, что такое совершенное атманиведанам. Вот. И как раз вот Ачарья говорит, что это то же самое, что муктанам парамагатихи. इदानीं मुक्तिः नाम किम्? मुक्तिः नाम किम्? मुक्तिः नाम स्वस्वरूप आनंद आविर्भावः। स्वस्वरूप आनंद आविर्भावः मुक्तिः। अस्माकं मुक्तिः उपलभ्यते इति उच्यते। श्रीकृष्णस्य भक्तिं कुर्मः तया भक्त्या किम् अस्माकम् उपलभ्यते? अस्माकं मुक्तिः उपलभ्यते। मुक्तिः नाम का? मोक्षः। मोक्षः नाम कः? मोक्षः नाम स्वस्वरूप आनंद आविर्भावः। स्वस्वरूप आनंद आविर्भावः अर्थात
वयं सर्वे जीवाः अस्माकं जीवेषु अस्मासु जीवेषु मध्ये आनन्दः वर्तते तादृश आनन्दस्य पूर्णरूपेण प्रकटनम् एव शास्त्रेषु मुक्तिः इति उच्यते इदानीं प्रकटनं भवति वा न भवति यतः जीवेषु यः आनन्दः वर्तते स तु आनन्दः अज्ञानेन आवृतः मायया आवृतः यदा भगवतः प्रसादः अनुग्रहः अस्माकम् उपरि भवति तदानीं भगवान् एव मायाम् अपनुदते मायां निराकरोति तदानीं अन्तःस्थितः आनन्दः आविर्भूतो भवति यथा an example that we are giving an example दीपः वर्तते दीपः प्रकाशमानः दीपः तस्य उपरि वयं ग्लास तस्य उपरि शरावं निक्षिपामः पात्रम् एकं पात्रं तथा निक्षिपामः यद्यपि दीपस्य प्रकाशः पात्रस्य अन्तः वर्तते एव परन्तु न दृश्यते यदा पात्रं स्वीकुर्मः अन्यत्र निक्षिपामः पात्रस्य अपसरणं कुर्मः तदानीं दीपस्य प्रकाशः सर्वत्र प्रसरति तद्वदेव जीवः आनन्दस्वरूपः परन्तु तस्य आनन्दम् अनुभवितुं जीवस्य न शक्यते कुतः अज्ञानेन सः आनन्दः आवृतः यदा अज्ञानरूप आवरणम् अपगच्छति भगवत् प्रसादेन तदानीं अस्माकम् आनंद अनुभवः भवति भविष्यति तादृश स्वरूपभूत आनन्दस्य अनुभवः एव मोक्षः इति उच्यते रशियन भाषायां वदति वा सर्वं लिखामि न श्रूयते पद्मावती किमपि आचार्य सर्वं लिखितं लिखितं वा एतद् रशियन भाषायां न वदति वा वदतु окей. Ачарья, он привел здесь пример с лампадкой.
и мы ее можем покрыть каким-то глиняным горшком, и тогда она будет светить, но этого свечения будет не видно. И точно так же душа, она по природе своей обладает блаженством, но сейчас, когда она покрыта невежеством или майей, этого блаженства у души не видно ее собственной природы. Вот. И когда по милости Господа этот покров уходит, то душа обретает мокшу или мукти и блаженство свое. Окей. Okay. Muktanam paramagatihi iti shabdasya Padmavati ayam arthaha. Muktanam parama ityasya arthaha sarve jivaha muktaha bhavanti. Tebhyaha jivebhyaha parama utkrishta bhavati lakshmihi. अतः मुक्तानां परमा इत्यस्य किम अर्थः मुक्तेभ्यः सकाशात् परमा उत्कृष्टा लक्ष्मीः तस्याः अपि आनन्दं भगवान् एव ददाति अतः परमायाः लक्ष्म्याः गतिः अयं भगवान् श्रीकृष्णः अतः मुक्तानां परमा गतिः इति उच्यते. То есть здесь интересно, что Кришна, он не только для освобожденных душ, не только им дает блаженство, но также и Лакшми, которую зовут Парама. Вот, то есть это как такая двандва самаса, да, мукта, не двандва, это просто вот для мукт, для освобожденных душ, и для Лакшми, он для них вот цель. अनन्तरम् अन्यः अत्र स्वारस्यं वर्तते. पद्मावती एतत् सर्वं जानातु संस्कृतभाषाज्ञानम् अभिवृद्धं भवति. अनन्तरं पुनः अन्यः अर्थः मुक्ताः जनाः वर्तन्ते जीवाः. मुक्तानां परः कः? चतुर्मुखः श्रेष्ठः. मुक्तेभ्यः सर्वश्रेष्ठः कः? परः चतुर्मुखः ब्रह्मा चतुर्मुख ब्रह्मा तस्य मा इत्यस्य अर्थः कः? ज्ञानम्. परमा इत्यस्य मुक्तानां परः वर्तते चतुर्मुखः तस्य मा ज्ञानम् ज्ञानम् वर्तते तस्य ज्ञानस्य आगतिः मा प्लस गतिः मा गतिः आगतिः इत्यपि पदच्छेदं कर्तुं शक्यते. ज्ञानस्य आगतिः नाम आगमनम्. आगमनं यस्मात् भवति? सः मुक्तानां परमागतिः. यस्मात् भवति? श्रीकृष्णस्य सकाशादेव भवति चतुर्मुखब्रह्मणः. अतः साक्षात् भगवान् श्रीकृष्णः मुक्तानां परमागतिः इति उच्यते. То есть, как я поняла, другое значение это то, что от Господа приходит знание даже к Господу Брахме, Господа Вишну, поэтому его так называют. अनन्तरं पुनः मुक्तानां परः. सर्वेभ्यः मुक्तेभ्यः परः कः? भगवान् एव. मा गतिः. मा मीन्स् लक्ष्मीः. लक्ष्म्याः अयमेव गतिः. मोक्षेऽपि आश्रयः लक्ष्म्याः कः? भगवान् एव. अतः मुक्तानां परमा गतिः इति पदच्छेदः. Прослушала. Про Джованнита вы не скажете, что здесь было? У меня тут домашние прибежали. Я что-то сижу, въезжаю, но как бы не очень так, чтобы... Во-первых, для меня как бы парама мага тихи, я поняла это как высшее знание, получение высшего знания, как бы. Ну, я, опять-таки, я не последняя инстанция. Сейчас я пересмотрю. Ачарья, can you repeat, please, the last meaning?
मुक्तः नहीं, मुक्तानां परः श्रेष्ठः कः? विष्णुः। एवञ्च अनन्तरं मा मीन्स् लक्ष्मीः। लक्ष्म्याः गतिः आश्रयः। Ага, все, поняла. То есть здесь как Муктанам Парамаха, то есть это лучший среди освобожденных, это Вишну. И также он еще и Мага Тихи, то есть также он еще и прибежище Лакшми. Амачари. इदानीं भगवद्गीताम् अधिकृत्य किञ्चित् वदामि। यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः इति वर्तते। उपलब्धं वा श्लोकः 46 भगवद्गीतायां 46 श्लोकः। यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः इति वर्तते। इदानीं पद्मावती पठति, पुनः अहम् एकवारं वदामि। यावान् अर्थः उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः इति वर्तते। पठतु, श्लोकं पठतु। यावान् अर्थः उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। अस्य अर्थः कः? अस्य अर्थः अत्र इदानीं किमुच्यते इत्यत्र इदानीं जलाशयः वर्तते। जलाशयः नाम किं? पाण्ड्। पाण्ड्। इदानीं जलाशयः वर्तते। That pond is also very tiny one. There is a tiny jalashaya, tiny pond. तादृश जलाशयात् अस्माकं यावत् प्रयोजनम् उपलभ्यते तावत् प्रयोजनं महाजलाशयात् अस्माकम् उपलभ्यते वा न वा? अस्माकम् उपलभ्यते। तदेव उच्यते यावान् अर्थः उदपाने सर्वतः संप्लुतोदके तावान् अर्थः अस्माकम् उपलभ्यते। अतः अत्र किमुच्यते अस्मिन् श्लोके? अस्मिन् श्लोके किमुच्यते नाम इदानीं वेदेषु किमुच्यते? वेदेषु ज्योतिष्टोमेन स्वर्गकामो यजेत इति उच्यते। यस्य स्वर्गफले इच्छा वर्तते सः ज्योतिष्टोम इति नामधेयं यज्ञं यागं वा करोति। तेन तस्य कः लाभः भवति? कः अर्थः? तस्य प्रयोजनं किं? तस्य स्वर्गप्राप्तिः भवति। वेदे एव तदुक्तम्। एवञ्च वेदे वेदोक्तकर्म अनुष्ठानेन वेदे यः यागः विहितः
तादृश यागस्य करणेन अनुष्ठानेन स्वर्गरूपं फलम् उपलभ्यते। एवं चेत् यः भगवतः परोक्षज्ञानं सम्पाद्य अनन्तरं भगवतः अपरोक्षज्ञानं सम्पादयति तस्य पुरुषस्य स्वर्गे स्वर्गरूपं यत् फलम् आसीत् तदपि उपलभ्यते, तस्मात् अत्यधिकमपि फलम् उपलभ्यत एव इति। इदानीं a person is there, he got some facilities from the tiny pond, and then he gone to a very big sea or very big pond. There he will get the facilities, he will get all types of prayojanas from that big pond, and more than this tiny pond, he will get more and more facilities from that big pond. Ataha, why should we go to the tiny pond? A gentleman never go to a tiny pond because he is having he is having a very big pond. Then he cannot wish to leave that big pond, because what is the prayojana he wants? He will get all types of prayojana from that big pond only. Then he never wished to go for a tiny pond. Like that, a aparoksha gnani will get all types of prayojanas, all types of facilities, all types of joyness. Then that when aparoksha gnana gives like that, then why he wants to perform the yajna and yaga and to attain swargapala? Because he will get more than that swargapala in moksha. So why he want to try to attain this swargapala? Because he will get more than swargapala in moksha. Yadi swargapaladapi adhikam moksha rupa phale upalabhyate tarihi buddhiman purushaha swargapalam praptum prayatnam nakaroti moksha rupa phalam eva ichchati yatha kaschana purushaha बृहत् जलाशयं तस्य समीपे वर्तते, तत्र बहु जलम् उपलभ्यते, अन्यद् यद्यद् आवश्यकं वर्तते तत्सर्वमपि बृहत् जलाशये तस्य उपलभ्यते एव। एवं चेत् सः अल्पजलाशयं प्रति कुतः गच्छति? अल्पजलाशयं प्रति नैव गच्छत्येव। तद्वदेव अस्माभिः किं करणीयम् इति कृष्णः वदति। Последнее предложение было, что смысла нет идти к маленькому колодцу или пруду, вот, если можно пойти к большому и там исполнить гораздо больше, более возвышенные цели. Yes. अतः कृष्णः वदति मत्समीपं प्रति ये भक्ताः आगमिष्यन्ति तेषां कृते अहं मोक्षरूप फलमेव अहं दास्यामि। अतः मोक्षरूप फले किम् उपलभ्यते? यावत् प्रयोजनं स्वर्गरूप फलाद् उपलभ्यते
तदोपि अत्यधिकतया सहस्राधिकरीत्या मोक्षरूपफले प्रयोजनम् उपलभ्यते। एवं चेत् कः बुद्धिमान् पुरुषः मोक्षरूपफलं विहाय स्वर्गरूपफलं प्राप्तुं प्रवृत्तिं करोति? नैव प्रवृत्तिं करोति। अतः कृष्णः वदति, अतः वेदे यज्ञादिकं करणीयम् इति वर्तते, परन्तु तत्र मनसः अवस्थानं न भवेत्। तद्विहाय भक्तिं सम्पाद्य मम प्रसादस्य सम्पादने, मम अपरोक्षज्ञानस्य सम्पादने भवतां प्रवृत्तिः भवेत्। तेन अहं भवतां कृते साक्षात् मोक्षमेव अहं प्रयच्छामि। यदि मोक्षः उपलभ्यते तर्हि स्वर्गे यत् सुखम् उपलभ्यते तत् सुखमपि मोक्षे उपलभ्यते, तदोपि अत्यधिकं सुखं मोक्षे अस्माकम् उपलभ्यते। अतः कृष्णः वदति मां प्रति आगच्छन्तु इति कृष्णः स्वकीय भक्तिं सः प्रतिपादयति। अनन्तरम् अन्यः विशेषः वर्तते। कः विशेषः? भगवद्ज्ञानिनां ब्रह्मज्ञानिनां यत् फलम् उपलभ्यते, यत् फलम् उपलभ्यते, मोक्षरूपफलम् उपलभ्यते, तत् फलं यज्ञादिकर्म कुर्वतां प्रति न उपलभ्यते। अतएव То есть еще одна особенность в том, что вот этот самый плод, который дает Кришна, он не обретается, если человек совершает какие-то ритуалы, которые описаны в Ведах. अत्र ब्राह्मणस्य विजानतः इति वर्तते। ब्राह्मणः इत्यस्य अर्थः कः? यः ब्रह्म प्राप्नोति सः ब्राह्मणः भवति, अर्थात् अपरोक्षज्ञानी इत्यर्थः। यः अपरोक्षज्ञानी वर्तते सः ब्रह्म प्राप्नोति। एवञ्च अपरोक्षज्ञानिनां कृते मोक्षसुखम् उपलभ्यते। मोक्षे पुनः स्वर्गे यत् सुखम् उपलभ्यते तदपि मोक्षे उपलभ्यते। अतः अस्माभिः किं करणीयम्? There is one side there is a small well, and in another side a very big river is there. Where we have to go? If we want a very good drinking water sufficient, then whether we have to move for the well or to the river. That's what Krishna told here. Okay. Russian bhashayam uktam va? Uktam. यावान अर्थ उदपाने सर्वतः संप्लुतोदके तावान सर्वेषु वेदेषु ब्राह्मणस्य विजानतः. In English, what here says, the benefits begotten from the water in a well, like bathing, drinking, etc., can as well be had from the water in the ocean. Likewise, whatever is obtained by desire-oriented activities, kamya karmas like supernal pleasures and power,
is as well contained in the bounty garnered by the Aparokshagnani who attains Brahman. It is professed that the both do not stand on the same footing as one forgoes the profits secured by the other. The Kamya Karmin gains only perishable heavenly pleasures, while the Gnani, the Aparoksha Gnani, gets eternal facility alone. So the first one avails not the benefits of the second one. But this is not the whole truth. No doubt it is correct that the Kamya Karmin secures dwindling divine delights, but it is incorrect that the Gnanis obtain moksha to the exclusion of heavenly happiness. The Gnani bags moksha and the happiness enjoyed by the Kamya Karmins too. What cannot one achieve when the Lord of Lakshmi is pleased? Bhagavati prasanne Sriniketane kimalabhyam tadev uchyate Bhagavatepi. Bhagavati prasanne Sriniketane kimalabhyam Bhagavati prasanne Sriniketane iti tatrapi tadev uktam. Ataha yavanartha udapane sarvatah samplutodake tavan sarveshu vedeshu brahmanasya vijanatah iti tatra tasmin shloke etadev uktam. Hare Namaha. Anantaram etad vadami ekasya shlokasya arthaha jayatitedikam janmana vrajaha shrayata indida sadhu tatrahi daita drishyatam tvam didrikshatam tvayigata savaha tvam vichinvate Vrajajanartyahan virayoshitam Anantaram kim? Ninjanjanasmaya. Nijajanasmaya dhvamsanasmita bhajasake bhave kinkarismano jalaruhananam charu darshayan sharadudashaye sadhu jata sat sarasijodara sri mushadrisha suratanathate shul ashulka dasika varadanignato niha kim vadaha vishajalashayat Vyalarakshasat Varshamarutat Vaidyutanalat Vrushamayat Bhayat Vishwato Mukhat Vrushabhate Vayam Rakshita Muhum Sakalugopika Nandano Bhavan Akhila Dehinam Antaratmadrik Vikhanasarchito Vishwaguptaye Sakhaudehivan Sattvatangkule Virachita Bhayam Vrishnivaryate Sharanamiyusham Samsrute Bhayat Karasaroruham Kantakamadam Shirasidhehinaha Srikaragraham Pranatadehinam Papakarshanam Trinacharanugam
श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचेषु नः कृन्धि हृच्छयं मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमुह्यतीः अधरसीदुना आप्याययस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जना प्रहसितं प्रिया प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो या हृदि स्पृशः कुहकनो मनः क्षोभयन्ति चलसि यद्व्रजात् चारयन् पशून् नलिनसुन्दरं नाथ ते पदं शिलतृणाङ्कुरैः सीदतीति नः कलिलतां मनः कान्त गच्छति दिनपरीक्षये नीलकुन्तलैः वनरुहाननं बिभ्रदावृतं वनरजस्वलं दर्शयन् मुहुः मनसि न स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमञ्चते रमणनस्तनेषु अर्पयाधिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागविस्मारणं नृणां वितरवीरत्नः ते अधरामृतम् अटति यद्भवान् अन्हिकाननं त्रुटिर्युगायते त्वाम् अपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जडवदीक्षितां पक्ष्मनुदृशां पतिसुतान्वया भ्रातृबान्धवान् अतिविलङ्घ्यते हि अच्युतागताः गतिविदस्तवोद्गीतमोहिताः हितवयोषितः कस्त्यजेन्निशि रहसि संविदं हृच्छयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदुरश्रियो वीरवीक्ष्यते मुहुरतिस्पृहा मुह्यते मनः व्रजजनौकसां व्यक्तिरङ्गते वृजिनहन्त्र्यलं विश्वमङ्गलं भजमनाक्षनः त्वत्स्पृहात्मनां स्वजनहृद्रजां यन्निषूदनम् इति गोप्य प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदुःसुस्वरं राजन् कृष्णदर्शनलालसा तासाम् आविरभूत् शौरिः स्मयमानमुखाम्बुजः पीताम्बरधरस्रग्वी साक्षान् मन्मथः मन्मथः अटति वेद्भवान्
अन्हिकाननं त्रुटियुगायते त्वाम् अपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जडवदीक्षतां पक्ष्मनुदृशां तद्वक्तव्यम् अयं श्लोकः पद्मावती कृष्णं प्रति इदानीं गोपिकास्त्रियः वदन्ति किं वदन्ति हे कान्ता हे अतिसुन्दरा मनमोहक सुंदरा हे कांता कांत शब्दस्य सुंदर इत्यर्थः हे मनमोहक सुंदरा संततं वयं त्वत्संचिन्तनम् अंतरा व्यापारान्तरः न इष्यते संततं वयं त्वत्चिन्तने एव मग्नाः तद्विहाय अन्यं व्यापारं अन्यं व्यवहारं वयं न कुर्मः तत्र अस्माकं अभिलाषा नास्ति इति के वदन्ति गोपिकास्त्रियः वदन्ति हे कृष्ण सर्वदा अस्माकं मनसि भवानेव तिष्ठति भवतः चिन्तनम् एव कुर्मः मनसि एव भवतः दर्शनं भवति अस्माकम् अन्यत् कार्यं कर्तुम् अस्माकं मनः न प्रवृत्तं भवति इति वदति अटति यद् भवान् अन्हिकाननं तदुच्यते यद् भवान् यद् मीन्स यदा भवान् अन्हि मीन्स in the time in the daytime anhi means pratah kale yada diva kale kananam prati atati kananam prati gobihi sakam yada bhavan atati sarvatra sancharam karoti kanana madhye tada अस्माकं पुनः तव दर्शनं न भवति अतः अटति यद् भवान् अन्हिकाननम् अत्र अन्वयः कथं यदा भवान् अन्हि मीन्स् इन् द दिवा काननम् अटति कानने भवान् यदा सञ्चारं करोति तदा अस्माकं तव दर्शनं न भवति अतः किं भवति अस्माकं त्रुटियुगायते त्वाम् अपश्यताम् त्वाम् अपश्यताम् अस्माकं तव दर्शनं यदा न भवति तव दर्शनहीनाः वयं तदानीम् अस्माकं त्रुटियुगायते एकैकमपि क्षणम् अस्माकं युगवत् भवति युगसमानं भवति कृष्णः नैव समागतः कदा आगच्छति बहुकालम् अत्र गतम् इतोपि कृष्णः नागतवान् इत्येव अस्माकं मनसि पुनः पुनः चिन्ता भवति इति गोपिकास्त्रियः वदन्ति एकैकं क्षणम् अस्माकं युगसमं भवति इति तदुच्यते कुतः इति चेत् युगानि इव आचरति त्रुटि इति प्रातिपदिकग्रहणेन विभक्त्यन्तं पदं लक्षयति तत् परमाणुद्वय लक्षणः द्व्यणुकः द्व्यणुकत्रय लक्षणः त्रसरेणुः त्रयः त्रसरेणु वः त्रयः त्रसरेणवः त्रुटिः तादृश लेशकाल अवयवः शृणोति वा तादृश लेशकाल अवयवः वर्तते तत्त्रिभागस्तु वेद
तादृश लेशकाल अवयवः त्रुटिः इति उच्यते। तत् एकत्र उक्तम् अणुः द्वौ परमाणु स्यात्, अणुः द्वौ परमाणु स्यात्, त्रसरेणुः त्रयस्मृतः, जालार्क रश्म्यवगतः स्वमेव अनुपतन् अगात्, त्रसरेणु त्रिकं भुङ्क्ते यः कालः सा त्रुटिस्मृता इति वर्तते। त्रसरेणु त्रिकं भुङ्क्ते यः कालः सा त्रुटिस्मृता, तत्त्रिभागस्तु वेदः स्यात्, तैः त्रिभुस्तु लवस्मृतः, निमेषत्रिलवः ज्ञेयः, आमनातास्ते त्रयः क्षणः इत्यादि तृतीय स्कंद 12 अध्याय वचनम्। अतः त्रुटिः कालः अस्माकं तव दर्शनं विना युगायते, युगवदाचरति, युगानीव आचरति। अतः कुतः इति चेत् कुटिलकुन्तलं श्रीमुखञ्चते, तत् श्रीमुखं भवतः लक्ष्मीयुक्तम् अर्थात् कान्तियुक्तं तव मुखं। कीदृशं तव मुखं? कुटिलकुन्तलं श्रीमुखं। कुटिलकुन्तलं नाम कुटिलाः, कुन्तलाः, केशाः, यस्मिन् तत् कुटिलकुन्तलं नाम मुखे किं कुटिल curly hairs are already in the face of Krishna also. Okay, curly hairs are covering his face, covering in the border place only, not fully the face, in the border only. Kutila kuntalam srimukhanchate, srimukhanchate jadavadikshitam pakshmanudrusham तदेव उच्यते। पक्ष्माणि नेत्रच्छद रोमाणि नुदन्ति व्यतयन्ति इति पक्ष्मनुदः तादृश्यः दृशः यासान्ताः पक्ष्मनुदृशः तासाम् अर्थात् अनिमिषाक्षीणाम् अस्माकं पक्ष्मनुदृशां जडवदीक्षताम्। यथा जडवस्तु पश्यति तद्वत् जडवदीक्षताम् अस्माकं किं भवति? त्रुटिरपि युगायते इति उच्यते। अर्थात् किं वदन्ति ते? सर्वदा यदा श्रीकृष्णः भवति तदा गोपिका स्त्रियः किं कुर्वन्ति? तत्र पक्ष्मणां पुनः निमेषनं विहाय अनिमेषरूपेण सर्वदा श्रीकृष्णस्य एव दर्शनं कुर्वन्ति। इदानीं पुनः यदा श्रीकृष्णः वनं प्रति गच्छति तदानीं श्रीकृष्णदर्शनं नास्ति। अतः ताः वदन्ति अस्माकं सः त्रुटिः अपि कालः युगानि इव आचरति इति गोपिकास्त्रियः श्रीकृष्णं प्रति वदन्ति। अटति यद्भवान् अन्हिकाननं त्रुटिर्गायते त्वाम् अपश्यतां कुटिलकुन्तलं श्रीमुखञ्चते जडवदीक्षतां पक्ष्मनुदृशाम्। हरे नमः। श्रीकृष्णार्पणमस्तु। इदानीं कार्तिकमासः आरब्धः इदानीम्। अतः वृन्दावने सर्वत्र गोपिकागीतस्य पठनं भवति। अतः मया अद्य पूर्णतया एकवारं पठितवान्। इदानीं वृन्दावनमध्ये सर्वत्रापि गोपीगीतं वर्तते किल, तस्य गीतस्य सर्वत्र पठनं क्रियते, विशेषरूपेण कार्तिकमासे। इदानीं कार्तिकमासः आरब्धः, दिनद्वयम् इदानीं सञ्जातम्।
पुनः एकमासपर्यन्तं तथैव भवति। अतः कार्तिकमासे बहवः जनाः वृन्दावनप्रदेशं प्रति आगमिष्यन्ति। भवतामपि आगमनं भवेत्, तदा कृष्णः अनुग्रहं करोति। हरये नमः, श्रीकृष्णाय नमः। हरे नमः। हरे नमः। हरये नमः। नमः। धन्यवाद।